శ్రీమాత్రే నమ నమస్తే అండి నేను కిరణ్మై భక్తి సౌందర్యానికి స్వాగతం సంకష్టహార గణపతి స్తోత్రము ఈ స్తోత్రము నారద పురాణంలోనిది ఎంతటి కష్టాలనైనా తొలగించేటి మహిమాన్వితమైనది ఈ స్తోత్రము మనము ఏ కార్యాన్ని తలపెట్టినా ఆ కార్యంలో ఎటువంటి విఘ్నాలు కలగకుండా విజయవంతంగా ఆ కార్యం పూర్తవటానికి మొదటిగా వినాయకుడిని ప్రార్థిస్తాము అయితే సకల సంకష్టాలను తొలగించే గణపతి అనుగ్రహము కోసము సంకష్టహర గణపతి స్తోత్రాన్ని ప్రతిరోజు నాలుగు సార్లు ఆరు నెలల పాటుగా భక్తి శ్రద్ధలతో పఠించటము వలన గణేషుని అనుగ్రహము సులభంగా లభిస్తుంది అంతటి మహిమాన్వితమైన స్తోత్రాన్ని ఒక్కొక్కటిగా పదాలను విడదీసుకొని మనం నేర్చుకుందాము ముందుగా పదాలని విభజన చేసి చదువుకుంటూ తరువాత రెండేసి సార్లు కలిపి చదువుకుందాము नारदभुवाच प्रणम्य देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुः कामार्थसिद्धये प्रणम्य देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् कामार्थसिद्धये प्रणम्य सिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरे आयुः कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तमुद्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रमुचतुर्थकं प्रथमं वक्रतुण्डं च एकदन्तमुद्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रमुचतुर्थकं प्रथमं वक्रतुण्डं च एकदन्तमुद्वितीयकम् ृतीयं गजवक्त्रमुचतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमम् ంబోదర పంచమం సప్తమం విఘ్నరాజేంద్రం ధూమ్రవర్ణం తథాష్టమం నవమం ఫాంద్రం దశమం వినాయకం ఏకాదశం గణపతి ద్వాదసం గజాననం నవమం ఫాంద్రం దశమం వినాయకం ఏకాదశం గణపతి ద్వాదసం గజాననం नवमं फालचन्द्रञ्च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशैतानि नामानि त्रिसन्ध्यं यः पटेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो द्वादशैतानि नामानि त्रिसन्ध्यं यः पटेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो द्वादशैतानि नामानि त्रिसन्ध्यं यः पटेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्या धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम् विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम् विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थीलभते गतिं जपेद्गणपतिस्तोत्रं षड्भिर्मासैः ఫలం ేే సంవత్సర సిద్ధితే సంశయ జపేద్స్తోత్రం ష్భిర్మాసై ఫలం లభే సంవత్సరే సిద్ధిం లభతే నాత్ర సంశయ జపేద్స్తోత్రం షడ్భిర్మాసై ఫలం లభే సంవత్సరే సిద్ధి నాత్ర సంశయ अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वाय समर्पयेत् तस्य विद्या भवकेत् सर्वा गणेशस्य प्रसादतः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वाय समर्पयेत् तस्य विद्या भवकेत् सर्वा गणेशस्य प्रसादतः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वाय समर्पयेत् तस्य विद्या भवकेत् भवकेत्सर्वा गणेशस्य प्रसादतः प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुः कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तमुद्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रमुचतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादसं गणपतिं तु गजाननम् द्वादशैतानि नामानि त्रिसन्ध्यां यः पटेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनम् पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेद्गणपतिस्तोत्रं षड्भिर्मासैः फलम् लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवकेत्सर्वा गणेशस्य प्रसादतः श्रीमात्रे नमः